अथ लिङ्गधारणस्थलम् स्फाटिकं शैलजं वापि स्फाटिकं शैलजं वापि चन्द्रकान्तमयं तु वा चन्द्रकान्तमयं तु वा बाणं वा सूर्यकान्तं वा बाणं वा सूर्यकान्तं वा लिङ्गमेकं समाहरेत् लिङ्गमेकं समाहरेत् सर्वलक्षणसम्पन्ने सर्वलक्षणसम्पन्ने तस्मिन् लिङ्गे विशोधिते तस्मिन् लिङ्गे विशोधिते पीठस्थितेऽभिषिक्ते च पीठस्थितेऽभिषिक्ते च गन्धपुष्पादिपूजिते गन्धपुष्पादिपूजिते मन्त्रपूते कलां शैवीं मन्त्रपूते कलां शैवीं योजये द्विधिना गुरुः योजये द्विधिना गुरुः शिष्यस्य प्राणमादाय शिष्यस्य प्राणमादाय लिङ्गे तत्र निधापयेत् लिङ्गे तत्र निधापयेत् तल्लिङ्गं तस्य तु प्राणे तल्लिङ्गं तस्य तु प्राणे स्थापयेदेकभावतः स्थापयेदेकभावतः एवं कृत्वा गुरुर्लिङ्गम् एवं कृत्वा गुरुर्लिङ्गम् शिष्यहस्ते निधापयेत् शिष्यहस्ते निधापयेत् प्राणवद्धारणीयं तत् प्राणवद्धारणीयं तत् प्राणलिङ्गमिदं तव प्राणलिङ्गमिदं तव कदाचित् कुत्रचिद्वापि कदाचित् कुत्रचिद्वापि न वियोजय देहतः न वियोजय देहतः यदि प्रमादात् पतिते यदि प्रमादात् पतिते लिङ्गे देहान्महीतले लिङ्गे देहान्महीतले प्राणान् विमुञ्च सहसा प्राणान् विमुञ्च सहसा प्राप्तये मोक्षसम्पदः प्राप्तये मोक्षसम्पदः इति सम्बोधितः शिष्या इति सम्बोधितः शिष्या गुरुणा शास्त्रवेदिना गुरुणा शास्त्रवेदिना धारयेच्छाङ्करं लिङ्गं धारयेच्छाङ्करं लिङ्गं शरीरे प्राणयोगतः शरीरे प्राणयोगतः लिङ्गस्य धारणं पुण्यम् लिङ्गस्य धारणं पुण्यम् सर्वपापप्रणाशनम् सर्वपापप्रणाशनम् आदृतं मुनिभिः सर्वैः आदृतं मुनिभिः सर्वैः आगमार्थविशारदैः आगमार्थविशारदैः लिङ्गधारणमाख्याता
साधकैः द्विधा सर्वार्थ साधकैः बाह्यमाभ्यन्तरं चेति मुनिभिर्मोक्षकाङ्क्षिभिः चिद्रूपं परमं लिङ्गं शाङ्करं सर्वकारणं यत्तस्य धारणं चित्ते तदान्तरमुदाहृतम् चिद्रूपं हि परं तत्त्वम् शिवाख्यं विश्वकारणम् निरस्तविश्वकालुष्यं निष्कलं निर्विकल्पकम् सत्तानन्दपरिस्फूर्ति समुल्लासकलामयम् अप्रमेयमनिर्देश्यम् मुमुक्षुभिरुपासितम् परं ब्रह्म महालिङ्गम् प्रपञ्चातीतमव्ययम् तदेव सर्वभूतानां अन्तस्त्रिस्थानगोचरम् मूलाधारे च हृदये भ्रूमध्ये सर्वदेहिनां ज्योतिर्लिङ्गं सदा भाति यद्ब्रह्मेत्याहुरागमाः अपरिच्छिन्नमव्यक्तं लिङ्गं ब्रह्मसनातनम् उपासनार्थमन्तस्थम् परिच्छिन्नं स्वमायया लयं गच्छति यत्रैव जगदेतच्चराचरम् पुनः पुनः समुत्पत्तिम् तल्लिङ्गं ब्रह्म शाश्वतम् तस्मालिङ्गमिति ख्यातम् सत्तानन्दचिदात्मकम् बृहत्वाद्ब्रह्मणत्वाच्च
ब्रह्मशब्दाभिधेयकम् ब्रह्मशब्दाभिधेयकम् आधारे हृदये व्यापि आधारे हृदये व्यापि भ्रूमध्ये वा निरन्तरम् भ्रूमध्ये वा निरन्तरम् ज्योतिर्लिङ्गानुसन्धानम् ज्योतिर्लिङ्गानुसन्धानम् आन्तरं लिङ्गधारणम् आन्तरं लिङ्गधारणम् आधारे कनकप्रख्यम् आधारे कनकप्रख्यम् हृदये विद्रुमप्रभम् हृदये विद्रुमप्रभम् भ्रूमध्ये स्फटिकच्छायम् भ्रूमध्ये स्फटिकच्छायम् लिङ्गं योगी विभावयेत् लिङ्गं योगी विभावयेत् निरुपाधिकमाख्यातम् निरुपाधिकमाख्यातम् लिङ्गस्यान्तरधारणम् लिङ्गस्यान्तरधारणम् विशिष्टं कोटिगुणितम् विशिष्टं कोटिगुणितम् बाह्यलिङ्गस्य धारणात् बाह्यलिङ्गस्य धारणात् ये धारयन्ति हृदये ये धारयन्ति हृदये लिङ्गं चिद्रूपमैश्वरम् लिङ्गं चिद्रूपमैश्वरम् न तेषां पुनरावृत्तिः न तेषां पुनरावृत्तिः घोरसंसारमण्डले घोरसंसारमण्डले अन्तर्लिङ्गानुसन्धानम् अन्तर्लिङ्गानुसन्धानम् आत्मविद्यापरिश्रमः आत्मविद्यापरिश्रमः गुरूपासनशक्तिश्च गुरूपासनशक्तिश्च कारणं मोक्षसंपदा कारणं मोक्षसंपदा वैराग्यज्ञानयुक्तानां वैराग्यज्ञानयुक्तानां योगिनां स्थिरचेतसां योगिनां स्थिरचेतसां अन्तर्लिङ्गानुसन्धाने अन्तर्लिङ्गानुसन्धाने रुचिर्बाह्येन जायते रुचिर्बाह्येन जायते ब्रह्मा विष्णुश्च रुद्रश्च ब्रह्मा विष्णुश्च रुद्रश्च वासवाद्याश्च लोकपाः वासवाद्याश्च लोकपाः मुनयः सिद्धगन्धर्वाः मुनयः सिद्धगन्धर्वाः दानवा मानवस्थत दानवा मानवस्थत सर्वे च ज्ञानयोगेन सर्वे च ज्ञानयोगेन सर्वकारणकारणम् सर्वकारणकारणम् पश्यन्ति हृदये लिङ्गम् पश्यन्ति हृदये लिङ्गम्
परमानन्दलक्षणम् तस्मात् सर्वप्रयत्नेन शाङ्करं लिङ्गमुत्तमम् अन्तर्विभावयेद्विद्वान् अशेषक्लेशमुक्तये अन्तर्धारयितुं लिङ्गम् अशक्तः शक्त एव वा बाह्यं च धारये लिङ्गम् तद्रूपमिति निश्चय लिङ्गं तु त्रिविधं प्रोक्तम् स्थूलं सूक्ष्मं परात्परम् इष्टलिङ्गमिदं स्थूलम् यद्बाह्ये धार्यते तनौ प्राणलिङ्गमिदं सूक्ष्मम् यदन्तर्भावनामयम् परात्परं तु यत् प्रोक्तम् तृप्तिलिङ्गं तदुच्यते भावनातीतमव्यक्तम् परब्रह्मशिवाभिधम् इष्टलिङ्गमिदं साक्षात् अनिष्टपरिहारतः धारयेदवधानेन शरीरे सर्वदा बुधः मूर्ध्निवा कण्ठदेशे वा कक्षे वक्षस्थलेऽपि वा कुक्षौ हस्तस्थले वापि धारये लिङ्गमैश्वरम् नाभेरधस्तालिङ्गस्य धारणं पापकारणम् जटाग्रेत्रिकभागे च मलस्थानेन धारयेत् लिङ्गधारी सदा शुद्धो निजलिङ्गं मनोरमम्
अर्चयेद्गन्धपुष्पाद्यैः अर्चयेद्गन्धपुष्पाद्यैः करपीठे समाहितः करपीठे समाहितः बाह्यपीठार्चनादेतत् करपीठार्चनं वरम् करपीठार्चनं वरम् सर्वेषां वीरशैवानां सर्वेषां वीरशैवानां मुमुक्षूणां निरन्तरम् मुमुक्षूणां निरन्तरम् ब्रह्मविष्णवादयो देवा ब्रह्मविष्णवादयो देवा मुनयो गौतमादयः मुनयो गौतमादयः धारयन्ति सदा लिङ्गम् धारयन्ति सदा लिङ्गम् उत्तमाङ्गे विशेषतः उत्तमाङ्गे विशेषतः लक्ष्म्यादिशक्तयः सर्वाः लक्ष्म्यादिशक्तयः सर्वाः शिवभक्तिविभाविताः शिवभक्तिविभाविताः धारयन्त्यलिकाग्रेषु धारयन्त्यलिकाग्रेषु शिवलिङ्गमहर्निशम् शिवलिङ्गमहर्निशम् वेदशास्त्रपुराणेषु वेदशास्त्रपुराणेषु कामिकाद्यागमेषु च कामिकाद्यागमेषु च लिङ्गधारणमाख्यातम् लिङ्गधारणमाख्यातम् वीरशैवस्य निश्चयात् वीरशैवस्य निश्चयात् ऋगित्याः पवित्रं ते ऋगित्याः पवित्रं ते विततं ब्रह्मणस्पते विततं ब्रह्मणस्पते तस्मात् पवित्रं तल्लिङ्गम् तस्मात् पवित्रं तल्लिङ्गम् धार्यं शैवमनामयम् धार्यं शैवमनामयम् ब्रह्मेति लिङ्गमाख्यातम् ब्रह्मेति लिङ्गमाख्यातम् ब्रह्मणः पतिरीश्वरः ब्रह्मणः पतिरीश्वरः पवित्रं तद्धि विख्यातम् पवित्रं तद्धि विख्यातम् तत्सम्पर्कात्तनुः शुचिः तत्सम्पर्कात्तनुः शुचिः अतप्ततनुरग्नो वै अतप्ततनुरग्नो वै आमः संस्कारवर्जितः आमः संस्कारवर्जितः दीक्षया रहितः साक्षात् दीक्षया रहितः साक्षात् नाप्नुयालिङ्गमुत्तमम् नाप्नुयालिङ्गमुत्तमम् अघोरापापकाशीति अघोरापापकाशीति याते रुद्रशिवातनुः
या ते रुद्र शिवा तनु यजुषा गीयते यस्मात् तस्माच्छैर्वो घवर्जितः यो लिङ्गधारी नियतान्तरात्मा नित्यं शिवाराधनबद्धचित्तः सधारयेत् सर्वमलापहत्यै भस्मामलं चारु यथा प्रयोगम् इति लिङ्गधारणस्थलम् ॐ तत्सदिति श्रीशिवगीतेषु सिद्धान्तागमेषु शिवाद्वैतविद्यायां शिवयोगशास्त्रे श्रीरेणुकागस्त्य संवादे वीरशैवधर्मनिर्णये श्रीशिवयोगिशिवाचार्यविरचिते श्रीसिद्धान्तशिखामणौ भक्तस्थले गुरुकारुण्यस्थललिङ्गधारणस्थलप्रसङ्गो नाम षष्ठः परिच्छेदः